ॐ श्री सांब सदाशिवाय नमः। श्री शिव सहस्रनाम स्तोत्रम्। ॐ स्थिरः स्थाणुः प्रभुर्भानुः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चरमी शिखण्डी च सर्वाङ्गः सर्वभावनः हरिश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः शमशानचारी भगवानः खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतश्च विरूपो वामनो मनोः लोकपालोऽन्तरहितात्मा प्रसादो हयगर्धभिः पवित्रश्च महाश्चैव नियमो नियमाश्रयः सर्वकर्मा स्वयंभूश्चादिरादिकरो निधिः सहस्राक्षो विरूपाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यः गतिः केतुर्ग्रहो ग्रहपतिर्वरः अद्रिरद्रियालयः कर्ता मृगबाणार्पणो नगः महातपा घोरतपा दीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महातपाः सुवर्णरेताः सर्वज्ञः सुबीजो वृषवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः काम एव च पवित्रं परमं मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी बाणहस्तः कपालवान् अशनीशतघ्नी खड्गी पट्टिशी चायुधी महान् श्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्त्रश्चोदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च श्रृगालरूपः सर्वार्थो मुण्डः कुण्डिकमण्डलः अजश्च मृगरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेतोर्ध्वलिङ्गः ऊर्ध्वशायी नभस्थलः त्रिजटैश्चिरवासाश्च रुद्रः सेनापतिर्विभुः अहश्चरोथनक्तं च तिग्ममन्युः सुवर्चसः गजः दैत्यः लोको लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः कालयोगी महानादः सर्ववासश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधनः सर्वाधारो मितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलासकः घोरो महातपाः पाशो नित्यो गिरिचरो नभः सहस्रहस्तो विजयो व्यवसायो ह्यनिन्दितः अमर्षणो मर्षणात्मा यज्ञः कामनाशनः दक्षयज्ञापहारी च सुसहो मध्यमस्तथा
तेजोपहारि बलः मुदितोऽर्थो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृषकर्णस्थितिर्विभुः सुदीक्ष्णनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकाल्वितः विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जयो विजयकाल्वितः ज्योतिषामयनं सिद्धिः सन्धिर्विग्रह एव च शिखी दण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली वैणवी पणवी ताली कालः कालकटङ्कटः नक्षत्रविग्रहविधिर्गुणवृद्धिर्लयो गमः प्रजापतिर्दिशा बाहुर्विभागः सर्वतोमुखः विमोचनः सुरगणो हिरण्यकवचोद्भवा मेढ्रजो बलचारी च महाचारीस्तु ततस्तथा सर्वतुर्यनिनादी च सर्ववाद्यपरिग्रह व्यालरूपो बिलावासी हेममाली तरङ्गवितः त्रिदशस्त्रीकालधृकः कर्म सर्वबन्धविमोचनः बन्धनस्त्वा सुरेन्द्राणां युधिशत्रुविनाशनः सांख्यप्रसादो सुरवासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागश्चातुल्यो यज्ञभाग्वितः सर्वावासः सर्वचारी दुर्वासा वासवो मरः हेमो हेमकरो यज्ञः सर्वधारीधरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्वचिरनिवासनः मुख्यो मुख्यश्च देहश्च देहरिद्धिः सर्वकामदः सर्वकामप्रसादश्च सुबलो बलरूपधृकः सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिधिरूपश्च निपाति उरगः खगः रौद्ररूपोऽसुरादित्यो वसुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्वावासी श्रियावासी उपदेशकरो हरः मुनिरात्मपतिर्लोके सम्भोज्यश्च सहस्रदः पक्षी च पक्षिरूपी चातिदीप्तो विशाम्पतिः उन्मादो मदनाकारो अर्थार्थकररोमशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगापहारी च सिद्धः सर्वार्थसाधकः भिक्षुश्च भिक्षुरूपश्च विषाणी मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमुस्तम्भनैव च ऋतुः करः कालो मधुर्मधुकरो चलः वानस्पत्यो वाजसेनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी सुचार्वितः ईशान ईश्वरः कालो निशाचारी पिनाकधृकः निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगस्याक्षी निहन्ता च कालो ब्रह्मविदाम्बरः चतुर्मुखो महालिङ्गः
चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो लोकाध्यक्षो युगावः बीजाध्यक्षो बीजकर्ता ध्यात्मानुगतो बलः इतिहासकरः कल्पो गौतमोऽथ जलेश्वरः दम्भो ह्यदम्भो वैदम्भो वैश्यो वश्यकरः कविः लोककर्ता पशुपतिर्महाकर्ता महौषधिः अक्षरं परमं ब्रह्म बलवानः शक्र एव च नितिर्ह्यनितिः शुद्धात्मा शुद्धो मान्यो मनोगतिः बहुप्रसादः स्वपनो दर्पणोऽथ त्वमित्रजितः वेदकारः सूत्रकारो विद्वानः समरमर्दनः महामेघनिवासे च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यो वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रः स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भः परो युवा कृष्णवर्णः सुवर्णश्चेन्द्रियः सर्वदेहिनामः महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो दिगालयः महादन्तो महाकर्णो महामेढ्रो महाहनुः महानासो महाकम्बुर्महाग्रीवः शंशान्ध्रिकः महावक्ष्या महोरस्को अन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजडः असपत्नः प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव वाजितश्च महामुनिः वृक्षाकारो वृक्षकेतो रनलो वायुवाहनः मण्डली मेरुधामा च देवदानवदर्पः अथर्वशीर्षः सामास्य ऋकः सहस्रामितेक्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्चाभिगम्यः सुदर्शनः उपहारप्रियः शर्वः कनकः काञ्चनः स्थिरः नाभिर्नन्दिकरो भाव्यः पुष्करस्थपतिः स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तकलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतभावनसारथिः भस्मशायी भस्मगोप्ता भस्मभूतस्तरुणगणः अगणश्चैव लोपश्च महात्मा सर्वपूजितः शङ्कुस्त्रिशङ्कुः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः कपोतस्थो विश्वकर्मापतिर्वरः शाखो विशाखस्ताम्रोष्ठो ह्यमुजालः सुनिश्चयः कपिलो कपिलः शूरायुश्चैव परोपरः गन्धर्वो ह्यदितिस्ताक्षर्यः सुविज्ञः सुसारथिः परश्वधायुधो देवार्थकारी सुबान्धवः तुम्बवीणी महाकोपोर्ध्व रेताजलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः
स यज्ञारिः स कामारिः महादंष्ट्रो महायुधः बाहुस्त्वनिन्दितः शर्वः शङ्करः शङ्करो धनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्नो निरतिश्च चेकितानो हरिस्तथा अजयकपाचकापाले त्रिशङ्कुर्जितः शिवः धन्वन्तरिर्धूम्रकेतुः स्कन्धो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोद्धरः प्रभावः सर्वगो वायुर्यमा सविता रविः उद्ग्रश्च विधाता च मान्धाता भूतभावनः रतितीर्थश्च वाग्मी च सर्वकामगुणावः पद्मगर्भो महागर्भश्चन्द्रवक्त्रो मनोरमः बलवाश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कालरूपी कुरुभूतो महेश्वरः सर्वाशयो दर्भशायी सर्वेषां प्राणिनां पतिः देवदेवः मुखो सक्तः सदसतः सर्वरत्नवितः कैलासशिखरावासी हिमवदः गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धनो वृक्षो नकुलश्चन्दनश्छदः सारग्रीवो महाजत्रो रलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगः केतुमाली सभावनः भूतालयो भूतपतिर्होरात्रमनिनिन्दितः वहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमानः मतिमानः दक्षः सत्कृतश्च युगाधिपः गोपलिर्गोपतिर्ग्रामो गोचर्मवसनो हरः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनामः प्रतिष्ठायी महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुरालश्च तपः कर्मरतिर्धनुः महागीतो महानृत्तो ह्यप्सरो गणसेवितः महाकेतुर्धनुर्धातुर्नैकसानुचरश्चलः आवेदनीय आवेशः सर्वगन्धसुखावः तोरणस्तारणो वायुः परिधावति चैकतः संयोगो वर्धनो वृद्धो महावृद्धो गणाधिपः नित्यात्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च द्विविधश्च सुपर्णवः आषाढश्च सुषाढश्च ध्रुवो हरिहणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणभूषितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्तांगो महार्णवनिपान्वितः मूलो विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणो निरोहश्च शलहारी महातपाः सेनाकल्पो महाकल्पो युगायुगकरो हरिः युगरूपो महारूपो
पवनो गहनो नगः न्यायनिर्वापणः पादः पंडितो ह्यचलोपमः बहुमालो महामालः सुमालो बहुलोचनः विस्तारो लवणः कोपः कुसुमः सफलोदयः वृषभो वृषभाङ्काङ्गो मणिबिल्लो जटाधरः इन्दुर्विसर्वः सुमुखः सुरः सर्वायुधः सः निवेदनः सुधाजातः सुगन्धारो महाधनुः गन्धमाली च भगवानः उत्थानः सर्वकर्मणां मन्थानो बहुलो बाहु सकलः सर्वलोचनः तरस्ताली करस्ताली ऊर्ध्वसंहननो वः छत्रं सुच्छत्रो विख्यातः सर्वलोकाश्रयो महान् मुण्डो विरूपो विक्रतो दण्डिमुण्डो विकुर्वणः हर्यक्षः ककुभो वज्रे दीप्तजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहु सर्वाङ्गः शरण्यः सर्वलोककृतः पवित्रं त्रिमधुर्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतघ्नि शतपाशधृकः पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृतः ब्रह्मा ब्रह्मविदः ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजाः स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः चन्दनी पद्ममाला गर्यः सुरभ्युत्तरणो नरः कर्णिकार महास्त्रग्वी नीलमौलिः पिनाग्धृकः उमापतिरुमाकान्तो जह्नवी धृगुमाधवः वरो वराहो वरदो वरेशः सुमहास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः प्रीतात्मा प्रयतात्मा च संयतात्मा प्रधानधृकः प्रीतात्मा प्रयतात्मा च संयतात्मा प्रधानधृकः सर्वपार्श्वसुतस्तार्क्ष्यो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा सुवृषो गोवृषेश्वरः साध्य ऋषिर्वसुरादित्यो विवस्वानः सवितामृतः कलाकाष्ठालवो मात्रा मुहूर्तो हशपाः शणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्त्वनिन्दितः सदसदः व्यक्तमव्यङ्क्त पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपमः निर्वाणम् आह्लादनं चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणिः देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो देवो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भिदस्त्रीक्रमो वैद्यो विरजो विरजोऽम्बरः ईड्यो हस्ते सुरव्याघ्रो देवसिंहो नरर्षभः विबुधाग्रवरः श्रेष्ठः सर्वदेवोत्तमोत्तमः प्रयुक्तः शोभनो वज्रे शानः प्रभुरव्ययः गुरुः कान्तो निजः सर्गः पवित्रः सर्ववाहनः शृङ्गी शृङ्गप्रियो बभ्रो राजराजो निरामयः
अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेहो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सर्वभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म मुक्तानां परमा गतिः विमुक्तो मुक्ततेजाश्च श्रीमानः श्रीवर्धनो जगतः। ॐ नमः इति श्रीमहाभारते अनुशासनपर्वे श्रीशिवसहस्रनामस्तोत्रम् श्रीशिवार्पणमस्तु। ॐ श्री सांब सदाशिवाय नमः।